ओम गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिभिस्सीदसादनम् ओम श्री महागणपतये नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विषये भवरोगिणां निधये सर्वविद्यानां श्रीकृष्णामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। गुरुं दक्षिणामूर्तये नमः। ओम गणानां त्वा गणपतिं हवामहे हवामहे कविं कवीनामुपमस्रवस्तममित्युपमस्रवः ज्येष्ठराजं ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणस्पते शृण्वन्नोदिभिः साधनमिति साधनं नमस्ते रुद्र मन्यव उदो इत्युदो ईशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामिति बाहुभ्यामुदे नमः तैषु शिवतमेति शिवं बभूव धनुरिति धनुः शिवाय रव्याय यादव रुद्रमृडयेति मृडय यादे रुद्र शिवा तनूरघोरा अपापकाशिनीत्यपापकाशिनी नस्तनुवा शन्तमया गिरिशन्तमयेति शान्तमया गिरिशन्तेति गिरिशन्त अभिजागशीकेति जागशी गिरिशन्दस्ते गिरिशन्तेति गिरिशन्द हस्ते विभर्षि हस्तव इत्यस्तवे गिरित्रेति गिरित्र ताङ्गुरु माहि गुंसि पुरुषं जगदिति जगत् शिवेन वजसा त्वा गिरिशाश्च अच्छा वदामसीति वदामसि यदा नः सर्वमिदे जगदयक्ष्मम् अयक्ष्मगुं सुमना असदे सुमनायिति सोमना असदित्यसदे अवोचदधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो देव्यो भिषगिति भिषगे सर्वान् जम्बयन् सर्वास् यादुधान्य इति यादुधान्यः यस्ताम्रो अरुण उद भद्रुः सुमङ्गलः मङ्गलयिति सुमङ्गलः ये च इमां रुद्रा अभिदो सहस्रशः सहस्रश इति सहस्रशः एषा गुह्येन
धीमहि धीमहि असव्यः यो वसर्पति अवसर्पति नीलग्रीवः वसर्पतीत्यवसर्पति नीलग्रीवो विलोहितः नीलग्रीवहि नीलग्रीवः विलोहित इति विलोहितः उदैनम् येनं गोपाः गोपा अदृशन् गोपा इति गोपाः अदृशन् अदृशन्नुदहार्यः उदहार्य इत्युदहार्यः उदैनम् एनं विश्वा विश्वाभूतानि भूतानि सह दृष्टः दृष्टो मृडयादि हृदयादिनः नैदिनः नमो अस्तु अस्तु नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलग्रीवाय सहस्राक्षाय मीडुटे सहस्राख्यायेति सहस्र अक्षय मीडुष इति मीडुटे अधो ये अधो इत्यधो ये अस्य अस्य सत्त्वानः सत्त्वानोऽहम् अहं देव्यः तेभ्यो गरम् अकरं नमः नम इति नमः मुञ्ज कुञ्जधन्वनः अन्वनस्त्वं त्वमुभयोः उभयोरात्र्योः आमिरोज्या याश्च ते ते हस्ते हस्तैषवः ईशवः परा पराता भगवः भगवो वप भगव इति भगवः भवेति वप अपदत्यदनुः अवदत्येत्यवदत्य धनुस्त्वम् वदुं सहस्राक्ष सहस्राक्षशतेषु ते सहस्राकेति सगत्र अक्ष शतेषु दयिति शत इषु ते निशीर्यः शल्याना निशीर्येति निशीर्य शल्याना मुगा मुखा शिवः शिवो नः न सुमनः सुमना भव सुमना इति सुमना भवेति भव विज्यम् धनुः वेद्यमिति वेद्यम् धनुःकवर्धिनः वर्धिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवागम् मुदा बाणवानिति बाणवाने उदेत्युदा वने सन्न्यस्य अस्येषवः ईशव आबुः आबुलस्य अस्य निषङ्गतिः निषङ्गतिरिति निषङ्गतिः यादे देहेदिः हेतुर्मीरुष्टम मीडुष्टमहस्ते मीरुष्टमेति मीडुः मम हस्ते बभूव बभूवदे ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वतः विश्वतस्त्वम् मम यक्ष्मया अयक्ष्मया परि परिभुज भुजेति भुज नमस्ते ते अस्तु अस्त्वायुधाय आयुधायानातदाय अनातताय धृष्णवे अनातदायेत्यनातदाय धृष्णव इति धृष्णवे उपाभ्यामुद उतते ते नमः नमो बाहुभ्याम् बाहुभ्याम् तव बाहुभ्यामिति बाहुभ्याम् तव धन्वने धन्वन इति धन्वने परिणे हे धन्वनः धन्वनो हेदिः हेतिरस्मान् अस्मान् ऋणक्तु ऋणक्तु विश्वतः विश्वत इति विश्वतः अधो यः अधो इत्यधो य इषुदिः विशुदिस्तव इषुदिरिदिषुदिः तवारे आरे अस्मत् अस्मन्नि निदेहि देहिताम् तमिदिताम् नमो हिरण्यभागवे हिरण्यभागवे सेनान्ये हिरण्यभागव इति हिरण्यभागवे सेनान्ये दिशाम् सेनान्य इति सेनान्ये दिशाञ्च
शपदये पतये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनां हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां पतये नमः नमो नमः नमः सस्मिञ्जराय सस्मिञ्जराय तुषीमते तुषीमदे मदीनां तुषीमत इति तुषीमते पदीनां पतये नमः नमो नमः नमो बभ्रुषाय बभ्रुषाय विव्याधिने दिव्यादिने नाना विव्याधिन इति विव्याधिने अन्नानां पतये नमः नमो नमः नमो हरिकेशाय हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानां उपवीदिन इत्युपवीदिने पुष्टानां पतये नमः नमो नमः नमो भवस्य भवस्य हेत्यै हेत्यै जगदां जगतां पतये नमः नमो नमः नमो रुद्राय रुद्राय तताविने आददाविने क्षेत्राणाम् आतताविनयित्या तदाविने क्षेत्राणां पतये नमः नमो नमः सूताय सूदाय हन्त्याय अहन्त्याय वनानां पतये नमः नमो नमः नमो रोहिताय रोहिताय स्तपतये तपतये वृक्षाणां पतये नमः नमो नमः नमो मन्त्रिणे वाणिजाय वाणिजाय कक्षाणां पतये नमः नमो नमः नमो भुवन्तये भुवन्तये वारिवस्कृताय वारिवस्कृताय औषधीनां वारिवस्कृतायेति वारिवः कृताय औषधीनां पतये नमः नमो नमः नम उच्चैर्घोषाय उच्चैर्घोषाय क्रन्तयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्तयते पतीनाम् आक्रन्दयत इत्याक्रन्दयते पतीनां पतये नमः नमो नमः नमः कृष्णभीताय कृष्णवीताय दावते कृष्णभीतायेति कृष्णभीताय दापते सत्त्वनां पतये नमः नम इति नमः नमः सहमानाय सहमानाय निर्व्याधिने व्याधिन आव्यातिनीनां निर्व्याधिन इति निर्व्याधिने आव्यातिनीनां पतये आव्याधिनीनामित्याव्याधिनीनां पतये नमः नमो नमः नमः खगुबाय निषङ्गिणे शङ्गिणे स्तेनानां निषङ्गिण इति निषङ्गिणे स्तेनानां पतये नमः नमो नमः नमो निषङ्गिणे शङ्गिण इषुधिमदे निषङ्गिण इति निषङ्गिणे इषुधिमदे तस्कराणां इषुधिमद इति इषुधिमदे तस्कराणां पतये नमः नमो नमः नमो वञ्चते वञ्चते परिवञ्चते परिवञ्चते स्थायूनां परिवञ्चत इति परिवञ्चते स्थायूनां पतये नमः नमो नमः नमो निचेरवे निचेरवे परिचराय निचेरव इति नीचेरवे परिचरायारण्यानां परिचरायेति परिचराय अरण्यानां पतये नमः नमो नमः नमः श्रृगावि
सृगाविभ्यो जिगागंसभ्यः सृगाविभ्य इति सृगावीभ्यः जिगागंसभ्यो मुष्णदाम् जिगागुंसभ्य इति जिगागुंसतेभ्यः मुष्णदाम् पतये पतये नमः नमो नमः नमो असिमभ्यः असिमभ्यो नक्तम् असिमभ्य इत्यसिमतेभ्यः नक्तम् जरभ्यः शरभ्यः प्रगन्तानाम् शरभ्य इति चरदेभ्यः प्रगन्तानाम् पतये प्रगन्तानामिति प्रागन्तानाम् पतये नमः नमो नमः नम उष्णीजिणे उष्णीजिने गिरिचराय गिरिचराय कुलुञ्जानाम् गिरिचरायेति गिरिचराय कुलुञ्जानाम् पतये पतये नमः नमो नमः नम इषुमद्भ्यः इषुमभ्यो धन्वाविभ्यः इषुमद्भ्य इतीषुमदेभ्यः धन्वाविभ्यश्च तन्भाविभ्य इति तन्भाविभ्यः ओ नमः नमो नमः नमः तन्वानेभ्यः आदन्वानेभ्यः प्रतिददानेभ्यः आदन्वानेभ्य तन्वानेभ्यः प्रतिददानेभ्यश्च प्रतिदधानेभ्य इति प्रतिदधानेभ्यः ओ नमः नमो नमः नम आयच्छद्भ्यः आयश्चभ्यो विसर्जभ्यः आयच्छद्भ्य इत्यायच्छदेभ्यः विसर्जभ्यश्च विसृजद्भ्य इति विसृजदेभ्यः ओ नमः नमो नमः नमोऽस्यभ्यः अस्यभ्यो विद्यभ्यः अस्यभ्य इत्यस्य देभ्यः विद्यभ्यश्च विद्यभ्य इति विद्यदेभ्यः ओ नमः नमो नमः नम आसीनेभ्यः आसीनेभ्यश्च यानेभ्यः शयानेभ्यश्च ओ नमः नमो नमः नमः स्वपद्भ्यः स्वभ्यो जाग्रभ्यः स्वपद्भ्य इति स्वपदेभ्यः जाग्रभ्यश्च जाग्रद्भ्य इति जाग्रदेभ्यः ओ नमः नमो नमः नमस्तिष्ठद्भ्यः तिष्ठभ्यो दावभ्यः तिष्ठद्भ्य इति तिष्ठदेभ्यः दावभ्यश्च धावद्भ्य इति धावदेभ्यः ओ नमः नमो नमः नमः समाभ्यः सभाभ्यः सभापतिभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः शवः नमो नमः नमो नमः नमो अश्वेभ्यः अश्वेभ्यो अश्वपदिभ्यः अश्वपतिभ्यश्च अश्वपदिभ्य इत्यश्वपदिभ्यः ओ नमः नम इति नमः नम आव्यादिनीभ्यः आव्यादिनीभ्यो विविद्यन्तेभ्यः आव्यादिनीभ्य इत्याव्यादिनीभ्यः विविद्यन्तेभ्यश्च विविध्यन्तीभ्य इति विविध्यन्तीभ्यः ओ नमः नमो नमः नम उगणाभ्यः गणाभ्यस्त्रगंहदेभ्यः त्रिगुंहदीभ्यश्च ओ नमः नमो नमः नमो गृत्सेभ्यः ग्रस्तेभ्यो ग्रस्तपदिभ्यः गृत्सपदिभ्यश्च ग्रस्तपदिभ्य इति ग्रस्तपदिभ्यः शवः नमो नमः नमो नमः नमो प्रादेभ्यः प्रादेभ्यो प्रातपदिभ्यः प्रातपदिभ्यश्च प्रातपदिभ्य इति प्रातपदिभ्यः ओ नमः नमो नमः नमो गणेभ्यः गणेभ्यो गणपतिभ्यः गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः शवः नमो नमः नमो नमः नमो विरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्य इति विरूपेभ्यः
विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः शवः नमो नमः नमो नमः नमो महद्भ्यः महद्भ्यः क्षुल्लकेभ्यः महभ्य इति महद्भ्यः क्षुल्लकेभ्यश्च नमः वो नमः नमो नमः नमो रतिभ्यः रथेभ्यो रथेभ्यः रतिभ्य इति रतिभ्यः रथेभ्यश्च शवः नमो नमः नमो नमः नमो रथेभ्यः रथेभ्यो रथपतिभ्यः रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः वो नमः नमो नमः नमः सेनाभ्यः सेनाभ्यस्तेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानीभ्यः शवः नमो नमः नमो नमः नमः क्षत्रुभ्यः शत्रुभ्यः सङ्ग्रहीतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च सङ्ग्रहीतृभ्य इति सङ्ग्रहीतृभ्यः शवः नमो नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्य इति तक्षभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः शवः नमो नमः नमो नमः नमः कुलालेभ्यः कुलालेभ्यः कर्मालेभ्यः कर्मारेभ्यश्च शवः नमो नमः नमो नमः नमः पुञ्जिष्टेभ्यः कुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यश्च शवः नमो नमः नमो नमः नम इषुकृभ्यः ऋषुकृभ्यो दण्डकृभ्यः इषुकृभ्य इति इषुकृतेभ्यः दण्डकृभ्यश्च धन्वकृभ्य इति धन्वकृतेभ्यः शवः नमो नमः नमो नमः नमो मृगयुभ्यः मृगयुभ्यः श्वनिभ्यः मृगयुभ्य इति मृगयोभ्यः श्वनिभ्यश्च शनिभ्य इति शनिभ्यः शवः नमो नमः नमो नमः नमः श्वभ्यः स्वभ्यः स्वपदिभ्यः श्वभ्य इति श्वभ्यः स्वपदिभ्यश्च स्वपदिभ्य इति स्वपदिभ्यः शवः नमो नमः नम इति नमः नमो भवाय भवाय च रुद्राय रुद्राय च नमः नमः सर्वाय सर्वाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये नमः नमो नीलग्रीवाय नीलग्रीवाय च नीलग्रीवायेति नीलग्रीवाय सिद्धिकण्ठाय श्रीखण्डाय च सिद्धिकण्ठायेति सिद्धिकण्ठाय च नमः नमः कवर्दिने कवर्धिने च युक्तकेशाय युक्तकेशाय च युक्तकेशायेति युक्तकेशाय च नमः नमः सहस्राक्षाय सहस्राक्षाय च सहस्राक्षायेति सहस्राक्षाय शतधन्वने शतधन्वने च शतधन्वन इति शतधन्वने नमः नमो गिरिशाय गिरिशाय च शिविविष्टाय विविष्टाय च शिविविष्टाय इति शिविविष्टाय नमः नमो मीडुत्तमाय नीडोत्तमाय च मीडुत्तमायेति मीडुत्तमाय येषुमते विषुमदे च विषुमत इतीषु मदे च नमः ह्रस्वाय ह्रस्वाय च वामनाय वामनाय च नमः नमो बृहते बृहदे च वर्हीयते वर्हीयते च च नमः नमो वृद्धाय वृद्धाय च संवृद्वने संवृध्वने च संवृद्वन इति संवृद्वने च नमः नमो अग्र्याय अग्र्याय च प्रथमाय प्रथमाय च नमः नम आशवे आशवे च आजिराय अजिराय च च नमः शीघ्राय
शीघ्रियाय च शीभ्याय शीभ्याय च नमः नमः ऊर्म्याय ऊर्म्याय च चावस्वन्याय अवसुन्याय च अवस्वन्यायेत्यवस्वन्याय नमः नमः स्रोतस्याय स्रोतस्याय च दीप्याय दीप्याय च श्रेति च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च नमः नमः पूर्वजाय पूर्वजाय च पूर्वजायेति पूर्वजाय अपरजाय अपरजाय च अपरजायेत्यपरजाय च नमः नमो मध्यमाय मध्यमाय च अपगल्भाय अपगल्भाय च अपगल्भायेत्यपगल्भाय च नमः नमो जगन्याय जगन्याय च बुद्ध्याय बुद्ध्याय च नमः नमः सोऽभ्याय सोऽभ्याय च प्रतिसर्याय प्रतिचर्याय च प्रतिसर्यायेति प्रतिसर्याय नमः नमो याम्याय याम्याय च क्षेम्याय क्षेम्याय च च नमः नमः उर्वर्याय उर्वर्याय च कल्याय कल्याय च नमः नमः श्लोक्याय लोक्याय च सावधान्याय अवसान्याय च अवसान्यायेत्यवसान्याय नमः नमो वन्याय अन्याय च कक्ष्याय कक्ष्याय च नमः श्रवाय श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च प्रतिश्रवायेति प्रतिश्रवाय च नमः आजुषेणाय आजुषेणाय च आजुषेणायेत्याजो सेनाय आशुरदाय आसुरदाय च आशुरदायेत्याशुरदाय नमः नमः शूराय शूराय च आवविन्दते अवविन्दते च अवविन्दत इत्यवविन्दते नमः नमो वर्मिणे वर्मिणे च मरुदिने मरुदिने च नमः नमो बिल्मिने बिल्मिने च नवदिने नवदिने च नमः नमः श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनायेति श्रुतसेनाय वेदि च नमो दुन्दुभ्याय बन्धुभ्याय च आहनन्याय आहनन्याय च आहनन्यायेत्याहनन्याय नमः नमो कृष्णवे कृष्णवे च प्रमृषाय धनुषाय च प्रमृषायेति प्रमृषाय नमः नमो दूताय भूताय च प्रहिताय प्रहिताय च प्रहितायेति प्रहिताय नमः नमो निषङ्गिने निषङ्गिने च निषङ्गिन इति निषङ्गिने श्रुतिमदे श्रुतिमदे च श्रुतिमद इति श्रुतिमदे च नमः नमस्तीक्ष्णे शवे तीक्ष्णे शवे च तीक्ष्णे शव इति तीक्ष्ण इषवे आयुधिने आयुधिने च नमः नमः स्वायुधाय स्वायुधाय च आयुधायेति सो आयुधाय च सुधन्वने सुतन्वने च सुधन्वन इति सुधन्वने नमः नमः श्रुत्याय श्रुत्याय च पद्याय अध्याय च नमः खाट्याय आद्याय च दीप्याय दीप्याय च नमः नमः सूत्याय सूत्याय च सरस्याय सरस्याय च नमः नमो नाद्याय आद्याय च वैशन्ताय वैषन्दाय च नमः नमः कूप्याय गोप्याय च सावड्याय वट्याय च नमः नमो वर्ष्याय वर्ष्याय च वर्ष्याय अवर्ष्याय च नमः नमो मेघ्याय मेघ्याय च च
विद्यायेति विद्युत्याय नमः नमः इंद्रियाय इंद्रियाय च सादप्याय आदप्याय च आदप्यायेत्यादप्याय नमः नमो वाक्याय वाक्याय च रेष्म्याय रेक्मियाय च नमः नमो वास्तव्याय वास्तव्याय च वास्तुपाय वास्तुवाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय च रुद्राय रुद्राय च नमः नमस्ताम्राय ताम्राय च अरुणाय अरुणाय च नमः नमः शङ्गाय शङ्गाय च पशुपतये पशुपतये च पशुपतय इति पशुपतये नमः नमः उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वदाय अग्रे वदाय च अग्रे वदायेत्यग्रे वदाय दूरे वदाय दूरे वदाय च दूरे वदायेति दूरे वदाय नमः नमो हन्द्रे हन्द्रे च हनीयते अनीयते च नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्काराय हाराय नमः नमः शम्भवे शम्भवे च शम्भव इति शम्भवे मयो भवे मयो भवे च मयो भव इति मयः भवे च नमः नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय मयस्कराय मयस्कराय च मयस्करायेति मयः कराय नमः नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवतराय नमः नमस्कीर्त्याय कीर्त्याय च कौल्याय कौल्याय च नमः नमः पार्याय भार्याय च आवार्याय आर्याय च नमः नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रतरणाय उत्तरणाय उत्तरणाय च उत्तरणायेत्युत्तरणाय च नमः नमः आधार्याय आचार्याय च आधार्यायेत्याधार्याय आराध्याय आराध्याय च आराध्यायेत्याराध्याय नमः नमः शक्याय शक्याय च समेन्याय सैन्याय च च नमः नमः शिखत्याय शिखत्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्यायेति प्रवाह्याय चेति च नमः हिरण्याय हिरण्याय च प्रपत्याय प्रपत्याय च प्रपत्यायेति प्रपत्याय च नमः नमः किगुंशिलाय शिलाय च क्षयनाय शयनाय च नमः नमः कवर्धिने प्रवर्तिने च च पुरस्तये पुरस्तये च च नमः नमो गोष्ठ्याय गोष्ठ्याय च गोष्ठ्यायेति गोस्ताय च गृह्याय गृह्याय च च नमः नमः तल्प्याय कल्प्याय च गेह्याय गेह्याय च नमः नमः काट्याय काट्याय च गह्वरेष्ठाय गह्वरेष्ठाय च गह्वरेष्ठायेति गह्वरेष्ठाय नमः नमो हृदयाय हृदयाय च निवेश्याय निवेश्याय च निवेश्यायेति निवेश्याय नमः नमः पादं सव्याय पादं सव्याय च रजस्याय रजस्याय च च नमः नमः शुक्याय शुक्याय च हरित्याय हरित्याय च नमः नमो लोप्याय लोप्याय च चोल
कुलप्याय कुलप्याय च नमः नम ऊर्व्याय ऊर्व्याय च सूर्व्याय ऊर्व्याय च नमः नमः पर्ण्याय पर्ण्याय च पर्णसद्याय पर्णसद्याय च पर्णसद्यायेति पर्णसद्याय नमोपगुरमाणाय अपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय साभिघ्नते अभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः नम आखिदते आखिदते च आखिदत इत्याखिदते प्रखिदते प्रखिदते च प्रखिदत इति प्रखिदते स नमः नमो वः भक्तिरिगेभ्यः गिरिगेभ्यो देवानां हृदयेभ्यः हृदयेभ्यो नमः नमो विक्षीणकेभ्यः विक्षीणकेभ्यो नमः विक्षीणकेभ्य इति विक्षीणकेभ्यः नमो विचिन्वत्केभ्यः चिन्वत्केभ्यो नमः विचिन्वत्केभ्य इति विचिन्वत्केभ्यः नम आनिर्हतेभ्यः आनिर्हतेभ्यो नमः आनिर्हतेभ्य इत्यानिर्हतेभ्यः नम आमीवत्केभ्यः आनिवत्केभ्य इत्यामीवत्केभ्यः तापे अन्ततः अन्धसस्पदे पदे दरिद्रत दरिद्रन्नीललोहित नीललोहितेति नीललोहित येषां पुरुषाणां पुरुषाणामेषाम् येषां पशूनां पशूनां माभेर्मा मानः रोमो येषां इति मो येषां किं किञ्चन च नाममदे ममदित्याममद् यादे रुद्र रुद्रशिवा शिवा तनो शिवा शिवा विश्वाह वेदयी विश्वाह वेषजीति विश्वाह वेषजी शिवा रुद्रस्य वेषजी वेदयीतया मृडजीवते जीवसयिति जीवते इमागं रुद्राय रुद्राय तवदे तवसे कवर्तिने कवर्तिने क्षयद्वीराय क्षयद्वीराय क्षयद्वीरायेति क्षयत् वीराय प्रभरामहे परामहे मदिम् मदिमिति मदिम् यथा नः नश्यम् समसते असद्विपदे द्विपदे चतुष्पदे विपद इति द्विपदे चतुष्पदे विश्वम् चतुष्पद इति चतुःपदे विश्वम् पुष्टम् पुष्टं ग्रामे ग्रामे अस्मिन् अनातुरम् अनातुरमित्यनातुरम् मृडालः नो रुद्र रुद्रोदनः नूतनः मयस्कृति क्षयद्वीराय क्षयद्वीराय नमसा क्षयद्वीरायेति क्षयदे वीराय नमसा विदेम विदेमदे इति ते यच्छन् क्षयोश्च मनुः मनुरायजे आयते पिता आयत इत्यायजे पितापदे तदश्याम अश्याम तव रुद्र रुद्रप्रणीतौ प्रणीता विधिप्रानीतौ मानः महान्दम महान्दमुद मानः अर्पगम् मानः न उक्षन्तम् क्षन्तमुद उदमा मानः न उक्षितम् क्षिदमित्युक्षिदम् मानः वदीः वदीक्षितरम् पितरम् मोद मातरम् मातरम् प्रिया प्रिया मानः स्तनुवः तनुवो रुद्र रुद्ररीरिषः रीरिष इति रीरिषः
जनयेम मानः न आयुषि आयुषिमा मानः नो गोषो गोषुमा मानः नो अश्वेषु अश्वेषु रीरिषः रीरिष इति रीरिषः रीरान्मा मानः नो रुद्र रुद्रभामितः भामितो हविष्मन्दः हविष्मन्दो नमसा नमसा विधेम विधेमदे इति ते आरात्ते गोघ्ने गोग्न उत गोघ्न इति गोघ्ने उत पूरुषग्ने पुरुषघ्ने जगद्वीराय पूरुषग्न इति पूरुषग्ने जगद्वीराय सुन्दम् क्षयतिरायेति क्षयते वीराय सुन्दमस्मे अस्मे दे अस्मे इत्यस्मे अस्तु अस्तीत्यस्तु रक्षाय अभिजन तदेव देवब्रूहि ब्रूह्यत अथ च न शर्म शर्म यच्च यच्छद्दिवर्हा बर्हा इति बर्हा श्रुतम् श्रुतं गर्तसदम गर्तसदयुवानम् गर्तसदमिति गर्त सदम युवानम् मृगम् मृगन्न न भीमम् भीममुपहत्रम् उपहर्तृमुग्रम् उग्रमित्युग्रम् मृडाचरित्रे हरित्रे रुद्र रुद्रस्तवानः भवानो अन्यन्ते अस्मत् आत्मनि निपबन्धो भवन्तु सेना सेना इति सेना परिणः नो रुद्रस्य रुद्रस्य हेतिः हेतुर्वृणक्तो वृणक्तुपरि परिद्वेषस्य वेषस्य दुर्मतिः दुर्मतिरगायो दुर्मतिरिति दुर्मतिः अगायोरित्यगायो अमस्थिरा स्थिरा मघवद्भ्यः मघवद्भ्यस्तनुष्व मघवद्भ्य इति मघवदेभ्यः तनुष्वमीड्वः मीत्वस्तोकाय भोगाय तनयाय अनयाय मृडय मृडयेति मृडय मीडोष्टमशिवतम धीरुत्तमे धीरोत्तमा शिवतम शिवः शिवतमेति शिवतमा शिवो नः न सुमना सुमना भव सुमना इति सुमना भवेति भव परमे वृक्षे वृक्ष आयुतम् आयुधम् निधाय निधाय कृत्यम् निधायेति निधाय कृत्यम् वसानः वसान आचर परविनागम् विनागम् बिभ्रत् बिभ्रता गहि गहीरि गही विकिरित विलोहित विकिरिते दिवि गिरित विलोहित नमः विलोहिते दिवि लोहित नमस्ते अस्तु अस्तु भगवः भगव इति भगवः यास्ते हे सहस्रम् सकत्रगम् हेतयः हेतयोन्यम् अन्यमस्मत् अस्मन्नि पपन्तु भवन्तु इति सहस्राणि सहस्रधः सहस्रदा बाहुवो सहस्रधेति सहस्रधा बाहुवोस्तव तव हेतयः हेतय इति हेतयः तासामीशानः ईशानो भगवः भगवः पराजीना भगव इति भगवः पराजीनामुखा मुखाकृति कृतीति कृति सहस्राणि सहस्रजः सहस्रशो ये सहस्रश इति सहस्रशः ये रुद्राः रुद्रा अधि अधिभूम्याम् भूम्यामिति भूम्याम् सहस्रयोजने सहस्रयोजनेव सहस्रयोजन इति सहस्रयोजने अवदन्वानि धन्वानि धन्मसि तन्मसीति तन्मति अस्मिन्महति महत्यर्णवे अर्णवेऽन्तरिक्षे अन्तरिक्षे भवाः
अपादि अदित्यदि नीलग्रीवा शितिकण्ठा नीलग्रीवा इति नीलग्रीवाः शितिकण्ठा सर्वा शितिकण्ठा इति शितिकण्ठा सर्वा अधः क्षमाचरा क्षमाचरा इति क्षमाचरा नीलग्रीवा शितिकण्ठा नीलग्रीवा इति नीलग्रीवाः शितिकण्ठा दिवम् शितिकण्ठा इति शितिकण्ठा दिवगुं रुद्रा रुद्रा उपसृता उपसृता इत्युपसृता ये वृक्षेषु वृक्षेषु सत्पिञ्जरा सत्पिञ्जरा नीलग्रीवा नीलग्रीवा विलोहिता नीलग्रीवा इति नीलग्रीवाः विलोहिता इति विलोहिताः ये भूतानां भूतानामधिपतयः अधिपतयो विशिखासः अधिपतय इत्यधिपतयः विशिखासक्कवर्धिनः विशिखा च इति विशिखा च कवर्धिन इति कवर्धिनः ये अन्येषु अन्येषु विविध्यन्ति विविध्यन्ति पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु पिबतः विवधो जनानि जनानि जनाने ये पदां पदां पतिरक्षयः अधिरक्षय ऐलभृता पतिरक्षय इति पतिरक्षयः ऐलभृता यव्युतः यव्युत इति यव्युतः ये तीर्थानि तीर्थानि प्रचरन्ति प्रचरन्ति श्रीकाबन्धः प्रचरन्ति धिप्रश्चरन्ति श्रीकाबन्धो निषङ्गिणः श्रीकाबन्ध इति श्रीकाबन्धः निषङ्गिण इति निषङ्गिणः एतावन्तः एतावन्तश्च भूयागुंसः भूयागुंसश्च दिशः दिशो रुद्राः रुद्राभिदस्तिरे विदस्तिर इति विदस्तिरे सहस्रयोजने सहस्रयोजनेव सहस्रयोजन इति सहस्रयोजने अवधन्वानि धन्वानि धन्वति धन्वसीति धन्वसि नमो रुद्रेभ्यः रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे अन्तरिक्षे ये दिवि दिव्येषाम् येषामन्नम् अन्नं वादः पादो वर्षम् वर्षमिषवः ऋषभतेभ्यः येभ्यो दश दश प्राचीः प्राचीर्दश दश दक्षिणा दक्षिणादश दश प्रदीजे प्रतीचेर्दश दशोदीजे उदीचेर्दश दशोर्ध्वाः ऊर्ध्वास्तेभ्यः तेभ्यो नमः नमस्ते ते नः नो मृडयन्तो दयन्तु ते येयम् यं देक्ष्मः वैष्णो यः यश्च नो देष्टि देक्षितम् सम्बः ओजम्बे जम्बे ददामि ददामीति ददामि त्र्यम्बकं यजामहे त्र्यम्बकमिति अम्बकम् यजामहे सुगन्धे सुगन्धिं पुष्टिवर्धनम् सुगन्धिमिति सुगन्धे पुष्टिवर्धनमिति पुष्टिवर्धनम् सर्वारुकमिव इव बन्धनात् बन्धनात् मृत्योः मृत्योर्मुक्षीय मुक्षीयमामृतात् अमृतादित्यमृतात् यो रुद्रः रुद्र अग्रौ अग्नौ यः अप्सु अप्सु यः अप्सित्तवेत् योषधीषु ओषधीषु यः यो रुद्रः रुद्र विश्वाभुवन भुवना विवेज आविवेश तस्मै आविवेशेद्या विवेज तस्मै रुद्राय रुद्राय नमः नमो अस्तु अस्तित्वस्तु अग्नः विष्णु सजोषसा
अग्ना विष्णु इत्यग्ना विष्णु सजोषसेवा जोषसेति च जोषसा इमा वर्धन्तु वाङ्गिरः इति गिरः गृह्णैर्वाजेभिः आगतम् गतमिति गतम् आयश्च मे प्रसवः प्रसव इति प्रसवः मे प्रयतिः प्रयतिरिति प्रयतिः प्रसिद्धिः प्रसिद्धिरिति प्रसिद्धिः धीरिः मे क्रतुश्च ईश्वरः मे श्लोकश्च मे श्रावः मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणः प्राण इति प्राणः अपान इत्यपानः व्यानः ज्ञान इति विअनः मे चित्तं च आधीतमित्याधीतम् वाक् मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे चक्षुश्च मे बलं च मे ओजश्च मे सहश्च मे आयुश्च मे जरा च मे आत्मा मे तनुश्च मे शर्म च मे वर्म च मे अंगानि च मे हस्तानि च मे परोगं च मे शरीराणि च मविति मे मे आधिपत्यं च मे मन्युः च मे भामश्च मे अमश्च मे अम्बश्च मे देवा च महिमा च मे परिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुयाश्च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धेति श्रद्धा मे जगश्च मे धनं च मे वशश्च मे द्विषिश्च मे क्रीडा मे मोदश्च मे जातं मे जनिष्यमानं च मे सूक्तमिति सूक्तं मे सुकृतमिति सुकृतं मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखमिति सुखं मे सुपदमिति सुपदं मे वृद्धिश्च मे क्लृप्तं मे क्लृप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे
प्रियं प्रियञ्च समे अनुकामः अनुकामश्च अनुकाम इत्यनुकामः समे कामः कामश्च समे सौमनसः सौमनसश्च समे भद्रं भद्रञ्च समे श्रेयः श्रेयश्च समे वद्यः वद्यश्च समे यशः यशश्च समे भगः भगश्च समे द्रविणं द्रविणञ्च समे यन्ताज समे दत्ता भर्ताज समे क्षेमः देवश्च समे श्रुतिः श्रुतिश्च समे विश्वं विश्वञ्च समे महः महश्च समे संविदे संविश्च संविदिति संविदे समे ज्ञात्रं ज्ञापञ्च समे सोः सोश्च समे प्रदोः प्रदोश्च प्रदोर्निप्राप्तो धीरं क्षीरञ्च समे दयः यश्च समे मरुतं मृतञ्च समे अमृतञ्च यक्ष्मं अयक्ष्मञ्च समे अनामयते अनामयश्च समे जीवादुः जीवादुश्च समे दीर्घायुत्वं दीर्घायुत्वं च दीर्घायुत्वमिति दीर्घायुत्वं समे अनमित्रम् अनमित्रं च समे निर्भयम् अभयं च समे सुगं सुखं च सुगमिति सुगं समे शयनं शयनं च समे सूषा सुगाय सूषेषु उषा समे सुदिनं सुदिनं च सुदिनमिति सुदिनं समे मयिते च समे सुनृता सोमृता च पयः पयश्च समे रसः रसश्च समे श्रुतं श्रुतं च समे मधो मधु च समे शक्तिः लक्ष्मीश्च समे सभीरिः कपीदिश्च सभीरिः समे ऋषिश्च समे वृष्टिः वृष्टिश्च समे जैत्रं जैत्रं च समे महाौषध्य औचित्यं च औषध्यविद्यं समे रयिश्च समे राजश्च समे पुष्टं पुष्टं च समे पुष्टिश्च समे विभो विभुज विभो समे प्रभो प्रभुज भव्योदिप्राभो समे प्रभो प्रभुज समे भूयः भूयश्च समे पूर्ण पूर्णञ्च समे पूर्णतरं पूर्णतरं च पूर्णतरमिति पूर्णतरं समे अक्षितिः अक्षितिश्च समे भूयवाच समे इन्द्रं इन्द्रं च समे अक्षुत अक्षुश्च समे वीरयः वीरयश्च समे यवाश्च समे माषाश्च समे दिलाश्च समे बुद्धाश्च समे कल्वाश्च समे गोधूमाश्च समे मसुराश्च समे प्रियङ्गवश्च समे अणवश्च समे श्यामागाश्च समे हीमाराश्च समे महिरिमे समे वृत्तिकाज समे गिरयश्च समे पर्वताश्च समे शिखताश्च समे वनस्पतयः वनस्पतयश्च समे हिरण्यं च समे अयश्च समे शीलं च समे
वपुः प्रभुश्च समे श्यामं श्यामञ्च समे लोहं लोहं च समे अग्निः अग्निश्च समे महापः आपश्च समे विरुधः विरुधञ्च समे महोषधयः ओषधयश्च समे कृष्णपच्यं कृष्णपच्यञ्च कृष्णपच्यमिति कृष्णपच्यं समे कृष्णपच्यम् अकृष्णपच्यञ्च कृष्णपच्यमित्यकृष्णपच्यं समे ग्राम्याः ग्राम्याश्च समे पशवः पशव आरण्याः आरण्याश्च यज्ञेन यज्ञेन कल्पन्ताम् कल्पन्तां वित्तं वित्तञ्च समे वित्तिः वित्तिश्च समे बोधं बोधञ्च समे बोधिः बोधिश्च समे वसुतो वसुश्च समे वसुधिः वसतिश्च समे कर्म कर्म च समे शक्तिः शक्तिश्च समे अर्थः अर्थश्च समे मयेमः क्षेमश्च समे इति मे इतिश्च समे गतिः गतिश्च समे इति मे अग्निश्च समे इन्द्रः इन्द्रश्च समे सोमः सोमश्च समे इन्द्रः इन्द्रश्च समे सविता सविता च इन्द्रः समे इन्द्रः इन्द्रश्च समे सरस्वती सरस्वती च समे इन्द्रः इन्द्रश्च समे पूषा घोषा च समे इन्द्रः इन्द्रश्च समे बृहस्पतिः बृहस्पतिश्च समे इन्द्रः इन्द्रश्च समे मित्रः मित्रश्च समे इन्द्रः इन्द्रश्च समे वरुणः वरुणश्च समे इन्द्रः इन्द्रश्च समे रुद्रः च समे इन्द्रः इन्द्रश्च समे धाता धाता च समे इन्द्रः इन्द्रश्च समे विष्णुः विष्णुश्च समे इन्द्रः इन्द्रश्च समे अश्विनौ अश्विनौ च समे इन्द्रः इन्द्रश्च समे मरुतः मरुतश्च समे इन्द्रः इन्द्रश्च समे विश्वे विश्वे च समे देवाः देवा इन्द्रः इन्द्रश्च समे पृथिवी पृथिवी च समे इन्द्रः इन्द्रश्च समे अन्तरिक्ष अन्तरिक्षं च समे इन्द्रः इन्द्रश्च समे द्यौश्च समे इन्द्रश्च समे दिशः दिशश्च समे इन्द्रः इन्द्रश्च समे मूर्धा मूर्धज समे इन्द्रः इन्द्रश्च समे प्रजापतिः प्रजापतिश्च प्रजापतिरिति प्रजापतिः समे इन्द्रः इन्द्रश्च समे इति मे वंशश्च समे रश्मिः रश्मिश्च समे वेदाभ्यः अदाभ्यश्च समे अधिपतिः अधिपतिश्च अधिपतिरित्यधिपतिः समे भागंशुः उभागंशुश्च उभागंशुरित्युभागंशुः समे इन्द्रयामः अन्तर्यामश्च अन्तर्याम इत्यन्तः यामः समे इन्द्रवायवः ऐन्द्रवायवश्च इन्द्रवायव इत्यैन्द्रवायवः समे मैत्रावरुणः मैत्रावरुणश्च मैत्रावरुण इति मैत्रावरुणः समे महाश्विनः आश्विनश्च समे प्रतिप्रस्थानः प्रतिप्रस्थानश्च प्रतिप्रस्थान इति प्रतिप्रस्थानः समे शुक्रः शुक्रश्च समे मन्दिर समे आग्रयणः आग्रयणश्च समे वैश्वदेवः
वैश्वदेवश्च वैश्वदेव इति वैश्वदेवः चमे ध्रुवः ध्रुवश्च चमे वैश्वानरः वैश्वानरश्च चमे ऋतुग्रहाः ऋतुग्रहाश्च ऋतुग्रहा इत्यृतुग्रहाः चमे अधिग्राह्याः अधिग्राह्याश्च अधिग्राह्या इत्यधिग्राह्याः चमे ऐन्द्राग्रहाः ऐन्द्राग्नश्च ऐन्द्राग्नश्चैन्द्र अग्नः चमे वैश्वदेवः वैश्वदेवश्च वैश्वदेव इति वैश्वदेवः चमे मरुत्वदीयाः सरस्वतीयाश्च माहेन्द्रः महेन्द्रश्च माहेन्द्र इति महा इन्द्रः चमे महादित्यः आदित्यश्च चमे सावित्रः सावत्रश्च चमे सारस्वतः सारस्वतश्च चमे पौष्णः औष्णश्च चमे आत्मीवतः आग्निवतश्च आत्मीवत इति वात्मीवतः चमे आर्योजनः आर्योजनश्च आर्योजन इति हारियोजनः चमे चमे इत्मश्च चमे बर्हिः बर्हिश्च चमे दिक्तियाश्च सुजश्च चमे चमसाः समसाश्च ग्रावाणः यावानश्च चमे स्वरवः स्वरश्च चमे उपरवाः मानवाश्च उपरवा इत्युपरवाः चमे अधिशमने अधिशवने च अधिशमन इत्यधिशमने चमे द्रोणकलशः द्रोणकलशश्च द्रोणकलश इति द्रोणकलशः चमे वायव्यानि वायव्यानि च चमे भूतभृद भूतपृच्छ भूतभृदिति भूतभृद चमे आधवनीयः आधवनीयश्च आधवनीय इत्याधवनीयः चमे आग्नेन्द्रम् आग्नेध्रम् च आग्नेन्द्रमित्याग्ने इन्द्रम् चमे हविर्दानम् हविर्धानम् च हविर्दानमिति हविः दानम् चमे गृहाः गृहाश्च चमे सतः ततश्च चमे पुरोडाशाः पुरोडाशाश्च चमे पचताः पचताश्च चमे वभृताः अवृद्धश्च अवभृत इत्यवभृतः चमे स्वभाकारः स्वभाकारश्च स्वभाकार इति स्वभाकारः अग्निश्च चमे धर्मः धर्मश्च चमे अक्षः अर्कश्च सूर्यः रोजश्च चमे प्राणः प्राणश्च प्राण इति प्राणः चमे स्वमेधः अश्वमेधश्च अश्वमेध इत्यश्वमेधः चमे पृथिवी पृथिवीश अतिथिः अतिथिश्च चमे दितिश्च चमे द्यौः द्यौश्च चमे चत्वरि कैतवरी रङ्गुलयः अङ्गुरज्योतिषः दिशश्च चमे यज्ञेन यज्ञेन कल्पताम् कल्पन्ताम् मृगे वृक्ष चमे साम साम च चमे स्तोमः सोमश्च चमे यजुः यजुश्च चमे दीक्षा दीक्षा च चमे तपः तपश्च चमे मरुतो ऋतुश्च चमे व्रतम् व्रतम् च चमे अहोरात्रयोः अहोरात्रयोर्विद्या अहोरात्रयोरित्यः रात्रयोः वृष्ट्या बृहत्तदन्तरे बृहद्रदन्तरे च
बृहदे रसन्तरे शमे यज्ञेन कल्पेदा कल्पेदामिति कल्पेदा गर्भाश्च शमे वत्साः वत्साश्च शमे रविश्च द्रविरिदित्रे अभिः शमे द्रवीज द्रवीदित्रे अभिः शमे दिद्यवाड दिद्यवाच्च दिद्यवानिति दिद्यवाड शमे दिद्यौहि दिद्यौहि च शमे पञ्जाविः पञ्चाविश्च पञ्जाविः पञ्च अभिः शमे पञ्जावी पञ्चावि च पञ्जावीति पञ्च अभिः शमे त्रिवत्सः वत्सश्च त्रिवत्स इति त्रिवत्सः शमे त्रिवत्सा वत्सा च त्रिवत्सेति त्रिवत्सः तुर्यवाड् तुर्यवाडिति तुर्यवाड् शमे तुर्यौहि यौहि च पट्टवाद अष्टवाच्च पट्टवादिति पट्टवाद शमे पट्टौहि अष्टौहि च शमे औक्षा वंशा च शमे वशा वशा च शमे ऋषभः ऋषभश्च शमे वेगदे वेगश्च शमे अनड्वान् अनड्वान् च शमे धेनुः धेनुश्च शमे आयुः आयुर्यज्ञेन यज्ञेन कल्पदा कल्पदां प्राणः प्राणो यज्ञेन प्राण इति प्राणः यज्ञेन कल्पदा कल्पदामपानः अपानो यज्ञेन अपान इत्यपानः यज्ञेन कल्पदा कल्पदां ध्यानः ज्ञानो यज्ञेन ध्यान इति विअनः यज्ञेन कल्पदा कल्पदां चक्षुः चक्षुर्यज्ञेन यज्ञेन कल्पदां कल्पदाति श्रोत्रम् श्रोत्रं यज्ञेन यज्ञेन कल्पदा कल्पदां मनः मनो यज्ञेन यज्ञेन कल्पदां कल्पदां वाक् यज्ञेन यज्ञेन कल्पदा कल्पदां आत्मा यज्ञेन यज्ञेन कल्पदां कल्पदां यज्ञः यज्ञो यज्ञेन यज्ञेन कल्पदा कल्पदामिति कल्पदा एकाद शमे तिस्रः तिस्रश्च शमे पञ्च पञ्चद शमे सप्त सप्त च शमे नव नव च शमे एकादश एकादश च शमे त्रयोदश त्रयोदश च त्रयोदशेति त्रयः दश शमे पञ्चदश पञ्चदश च पञ्चदशेति पञ्च दश शमे सप्तदश सप्तदश च सप्तदशेति सप्त दश शमे नवदश नवदश च नवदशेति नव दश मयेकविंशतिः एकविंशतिश्च एकविंशतिरित्येक विंशतिः शमे त्रयोविंशतिः त्रयोविंशतिश्च त्रयोविंशतिरिति त्रयः विंशतिः पञ्चविंशतिः पञ्चविंशतिश्च पञ्चविंशतिरिति पञ्च विंशतिः सप्तविंशतिः सप्तविंशतिश्च सप्तविंशतिरिति सप्त विंशतिः नवविंशतिः नवविंशतिश्च नवविंशतिरिति नव विंशतिः एकत्रिंशत् एकत्रिंशच्च एकत्रिंशदित्येक त्रिंशत् त्रयस्त्रिंशत् त्रयस्त्रिंशच्च त्रयस्त्रिंशदिति त्रयः त्रिंशत् चतस्रः चतस्रश्च शमे अष्टौ अष्टौ च शमे द्वादश द्वादश च शमे
चतुर्विंशतिश्च चतुर्विंशतिरिति चतुर्विंशतिः अष्टाविंशतिः अष्टाविंशतिश्च अष्टाविंशतिरिति अष्टाविंशतिः त्रिविंशतिश्च षट्त्रिविंशतिश्च त्रिविंशतिरिति त्रिविंशति चत्वारिविंशतिश्च चतुश्चत्वारिविंशतिश्च अष्टाचत्वारिविंशतिश्च यज्ञनीरिति यज्ञनी बृहस्पतिरुक्तामतानि उत्थामतानि सगुंसिषते उत्थामतानि इत्युक्तामतानि सगुंसिषद्विश्वे देवासोक्तवाज पृथिवी सोक्तवाज इति सोक्तवाज पृथिवीमादः कर्मा मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदीं देवेभ्यः देवेभ्यो वाचमुद्यासम् उद्यासगुं शुश्रूषेण्या मनुष्येभ्यः देवा अवन्तु शोभायै पितरः अनुमदन्तो नितनपतये नितनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः सोमस्य सूर्यस्य सर्वलिङ्गं स्थापयत् पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः पवे भवोद्भवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः खलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा निवो मे अस्तु सदा शिवो नमो हिरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः ऋतगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं जयते सर्वो हेतरुद्रस्तस्मै रुद्राय नमो अस्तु रुद्राय प्रचेदते मेरुत्तमाय तव्यते वसन्तमगमृते सर्वो रुद्रस्तस्मै रुद्राय नमोऽस्तु नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्धकाय त्रिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः कालैररित्वमापन्नैः इन्द्रायामि सहस्रयुगे अग्निर्विभ्राट्निवसनः वायुद्वेगधिगद्रुतः संवत्सरो विष्णुवर्णैः नित्यास्तेऽनुजरास्तव सुब्रह्मण्योगं सुब्रह्मण्योगं सुब्रह्मण्यो तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् कात्यायनाय विद्महे शक्तिभक्ताय धीमहि तन्नो षण्मुखः प्रचोदयात् सनत्कुमाराय विद्महे शवाननाय धीमहि तन्नः स्कन्दः प्रचोदयात् अग्रे यजते मम त्वयेन्द्रापदे मम जते मिहावः अयं मूर्धा परमेष्टे सुवत्याः समानानामुत्तमश्लोको अस्तु भद्रं पश्यन्तमुपते दुरक्षे तवो देशां रयस्तु भस्वितः ततः क्षत्रं बलमोजश्च जातं तस्मै देवा अभिसन्नमन्तो धाता विधाता परमोदतन्त्रिक् प्रजापतिः परमेष्टे विराजा सोमाचन्ता कुञ्चिनिविदोमहापुरे तस्मै राष्ट्रमभिसन्नमाम अव्यावत्तन्तुपमेयसागमयकं चात्ताभिवतिर्वो अस्तु अस्य विज्ञानमनुसगं प्रबद्धमिमं रक्ष्यादनुजीवाद सर्वे भूतनादाय विद्महे भवत्पुत्राय धीमहि तन्नः शास्ता प्रचोदयात् आविर्भेर्भेर्यततो नभो नमाप्यायन हरिभो वर्धमानः यदा स्तोत्रभ्यो महिभोस्त्राजातिभो युष्टवासो अतरेष्याम ब्रह्म प्रावादिष्टदन्नो महादेव ॐ शान्ति शान्ति शान्तिः हर हर नमः पार्वतीपतये हर हर महादेव सर्वत्र गोविन्द नाम संकीर्तन गोविन्द गोविन्द सर्वेशा शिवचिदम्बर नमः कामाख्यै जगदम्बिके देवसेनाकान्तस्मरण जय जय सुब्रह्मण्य शिवगणाक्षं परिपूर्णम् इन्द्रस्तोमं विमदो क्षेमो अस्तु नः ആശാനോട് 22-ാം മാറ്റി ആമാ ഞാൻ പറഞ്ഞു ఇంత మాసం క్రమమానండి పుస్తకం కూడా ఈజీ మొదల భవిష్యత్తు కొంచెం ఇబ్బంది ఉన్నాను అక్షరంగా ఉంటుంది తెలియదు